प्रार्थनया वयम् आरम्भं कुर्मः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसार परमां माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। ईश्वर। पार्वती परमेश्वरौ। पार्वती परमेश्वरौ नमस्कृत्य वयम् अद्यतनवर्गस्य प्रारम्भं कुर्मः। गतवर्गे वयं त्रीन् श्लोकान् अधीतवन्तः। दिलीपे स्वस्य दुःखं वदति सति वसिष्ठः समाधि अवस्थायां गत्वा तस्य सन्ततेः स्तम्भकारणं ज्ञातुं शक्नोति। अनन्तरं सः दिलीपं वदति अपि। पुरा कस्मिंश्चित् काले इन्द्रस्य साहाय्यं विदधातुं सः स्वर्गं गतवान् आसीत्। तस्मात् पृथ्वीं प्रति यथा आगमिष्यति तस्मिन् समये कल्पतरु वृक्षस्य छायायां कामधेनु सुरभि नाम्ना कामधेनु उपविष्टा आसीत्। परन्तु दिलीपेन सा न दृष्टा। पुरा शक्रमुपस्थाय तवोर्विं प्रति यास्यतः आसीत् कल्पतरुच्छायाम् आश्रिता सुरभिः पथि। तव त्वया न दृष्टा सुरभि, तथापि तव मनसि किम् आसीत्, केन कारणेन दृष्टः इति अपि वसिष्ठः ज्ञापयति। धर्मलोपभयाद्राग्निं ऋतुस्नातामिमां स्मरन् प्रदक्षिणक्रियार्हायां तस्यां त्वं साधुनाचरः। यदा इमां राज्ञीं ऋतुस्नातामासीत् तस्मिन् समये यथा पत्नी ऋतुस्नाता भवति तस्मिन् समये यदा सम्भवति चेत् पत्या तया सह स्थातव्यम् इति अस्माकं धर्म धर्मेषु धर्मग्रन्थेषु उक्तमस्ति। तस्य धर्मनष्टः तस्मात् धर्मनष्टः न भवेत् इति कारणेन मया तत्र गन्तव्यम् इति दिलीपस्य मनसि चिन्ता आसीत्। अनेन त्वरया कुत्रापि न दृष्ट्वा स गच्छन् आसीत् इति। परन्तु प्रदक्षिणक्रियार्हायाम् अस्यां धेन्वां तव साधु नाचरः इति सः वसिष्ठः वदति। सा इयं कामधेनु प्रदक्षिणा क्रिया आर्हा इत्युक्ते पूजा योग्या अस्ति अपि। तथापि त्वया पूजा न कृता, अनेन तव दोषः जातः। वयं कस्मिंश्चित् समये जानन्तः अपि दोषान् कुर्मः। यदा कुत्रापि गच्छामः चेत् अस्माकं पादयोः अधः लघु सूक्ष्मः कीटाः कदाचित् मृताः भवन्ति। लघु पिपीलिकाः सन्ति, कदाचित् मृताः भवन्ति। नमस्ते महोदय। जानन्तः नमस्ते। जानन्तः अजानन् अपि अस्माकं दोषः भवति एव।
तस्य फलम् अस्माभिः प्राप्तव्यं भोक्तव्यमपि इति वसिष्ठः वदति। इदानीं त्वया तस्याः प्रदक्षिणा न कृता, परन्तु तेन कारणेन किम् अभूत् इति दिलीपः वसिष्ठः पुनः दिलीपं वदति। अवजानासि मां यस्मादतस्तेन भविष्यति मत्प्रसूतिम् अनाराध्य प्रजेति त्वां सशापसा सा कामधेनुसुरभिः त्वां सशाप। किं सशाप इति? अवजानासि यथा त्वं माम् अनादरं करोषि, तस्मात् तेन कारणेन तव अपि प्रजा न भविष्यति। कियत् पर्यन्तं न भविष्यति? यावत् पर्यन्तं मत्प्रसूतिम् अनाराध्य मम सन्ततेः पूजां न करोषि तावत् पर्यन्तं तव अपि प्रजा न भविष्यति इति सुरभिः दिलीपं सशाप इति वसिष्ठः ज्ञापयति दिलीपं। तव शापः किम् इति सः ज्ञापयति। कदाचित् दिलीपस्य मनसि आसीत् यत् यदा अहं श्रोतुं अशक्नोत् तर्हि अहं तत्र गत्वा क्षमायाचनां कर्तुं शक्नोमि स्म, परन्तु अयं शापः मया तु न श्रुतः। तर्हि केन कारणेन मया न श्रुतः इति इदानीं वसिष्ठः वदति दिलीपम्, एतस्मिन् तव कोऽपि दोषः नास्ति, अजानन् अपि तेन अयं दोषः कृतः। ओके मा। सर्वे म्यूट् भवन्तु कृपया। अहं शेर् करोमि। सर्वे द्रष्टुमर्हति वा, अर्हन्ति वा? आम् महोदय। 8सप्ततिः श्लोकः। कथं सः शापः दिलीपेन न श्रुतः इत्याह। स शापो न त्वया राजन्न च सार्थिना श्रुतः न दत्याकाशगङ्गायाः श्रोत्रस्युद्दाम दिग्गजे। स शापो न त्वया राजन्न च सार्थिना श्रुतः न दत्याकाशगङ्गायाः श्रोत्रस्युद्दाम दिग्गजे। बहु उत्तमः तत् उत्तमरीत्या वर्णनं क्रियमाणमस्ति अत्र। स शापो त्वया राजन् तव सार्थिना अपि न श्रुतम्। अस्य कारणं किम् इति बहु सुन्दररीत्या सः वदति। भवन्तः सर्वे कदाचित् सत्सप्तम्याः प्रयोगः जानीयुः इति मन्ये। आकाशगङ्गायाः तत्र प्रवाहः अस्ति। तत्र प्रवाहस्य बहु कोलाहलम् अभवत्, दीर्घध्वनिः तस्मिन् वर्तते। तस्मिन् स्रोतसि दिग्गजाः मज्जन्तः आसन्। मज्जन्तः इत्युक्ते स्नानं कुर्वन्तः आसन्। ते अपि दीर्घं कोलाहलं कुर्वन्तः मज्जन्तः आसन्। अनेन एतस्मात् कारणात् त्वया अयं शापः न श्रुतः इति स वदति। सत्सप्तम्याः प्रयोगः। नदति आकाशगङ्गायाः स्रोतसि उद्दाम दिग्गजे। केन कारणेन न श्रुतः? यदा नदति इत्युक्ते टू रोर, टू मेक अ लाउड साउंड, थंडर। सो उद्दाम नदति सति आकाशगङ्गायाः स्रोतसि उद्दाम दिग्गजे नदति सति स शापो त्वया न श्रुतः तव सार्थिना अपि न श्रुतः इति वसिष्ठः दिलीपं ज्ञापयति। श्लोकस्य अर्थः वयम् अवगन्तुं शक्नुमः। इदानीं सरलः श्लोकः एव अस्ति। द्वित्रिवारम् अस्य पारायणं कृत्वा व्याकरणविषयान् वयं स्वीकुर्मः। सशापो न त्वया राजन्न च सार्थिना श्रुतः न दत्याकाशगङ्गायाः श्रुतस्युद्दाम दिग्गजे। श्रोत्रस्युद्दाम दिग्गजे। इदानीम् एकमेकं कृत्वा यः पारायणं कर्तुम् इच्छति कृपया वदेयुः। हस्तम् उन्नयन्तु यत् कोऽपि किमपि वक्तुम् इच्छति। केयूर् महोदय।
धन्यवाद महोदय। तो शापो न त्वया राजन् न च सारथिना श्रुतः न दत्याकाशगङ्गाया स्रोतस्युद्दामदिग्गजे। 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 उत्तम उत्तम। सत्या भगिनी। महोदय नमस्ते महोदय। सशापो न त्वया राजन् न च सारथिना श्रुतः न दत् न न दत्याकाश गङ्गायाः स्रोतस्युद्दाम दिग्गजे। पुनः एकवारं। सशापो न त्वया राजन् ससारथि न च सारथिना श्रुतः न दत्याकाशगङ्गायाः स्रोतस्युद्दाम दिग्गजे। विसर्गस्य सकारादेशः भवति खलु तत्र, यथा वयम् उच्चारणं कुर्मः। गङ्गाया नदत्याकाशगङ्गायाः स्रोतस्युद्दामदिग्गजे। सशापो न त्वया राजन् न च सारथिना श्रुतः न दत्याकाशगङ्गाया स्रोतस्युद्दामदिग्गजे। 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 उत्तमं, धन्यवादः भगिनी। दक्षा भगिनी। सहसा न त्वया राजन् न च सारथिना श्रुतः न दत्याकाशगङ्गाया स्तोत्रश्चुद्दाम दिग्गजे। स्रोतस्युद्दामदिग्गजे। स्रोतस्युद्दामदिग्गजे। स्रोतस्युद्दाम दिग्गजे। उत्तम उत्तम। मैथिली भगिनी। नमस्कार महोदय। अद्य नमस्कार। अहं भवत्याः प्रथमदिनम् आगतवती। प्रथमं वर्गमस्ति। यत् भवती वक्तुम् इच्छति चेत् वक्तुं शक्नोति, अन्यथा सत्यासी भगिनीम् आह्वयामि। अहम् इदानीं शृणोमि महोदय। अस्तु, अग्रिम कक्षा। अस्तु, चिन्ता मास्तु। सत्यासी भगिनी क्षम्यतां वदतु। महोदय। नमो नमः महोदय। नमो नमः, स्वागतम्। सशापो न त्वया राजन्न च सारथिना श्रुतः न दत्याकाशगङ्गाया स्रोतस्युद्दामदिग्गजे। समीचीनम्, उत्तमम् उत्तमं भगिनी। धन्यवादः महोदय। अन्य कोऽपि वक्तुम् इच्छति वा? अस्तु, तत्र पदच्छेदः कः करोति वा? अहं करोमि वा महोदय? हाँ, सत्या भगिनी करोतु। सः शापः न त्वया राजन् न च सारथिना श्रुतः नदति आकाशगङ्गायाः स्रोतसि उद्दामदिग्गजे। उत्तमम् उत्तमम्। सन्धि अपि हाँ, वदतु, सन्धि वदतु। सन्धि नदत्याशगङ्गायाः नदति आकाशगङ्गायाः यण् सन्धि। सः विसर्गस्य लोपः। केन कारणेन लोपः अभवत्? सः एषः इति पदम् अस्ति चेत् विसर्गस्य लोपः भवति। केवलं पदमस्ति चेत् विसर्गस्य लोपः न भवति, तत्परं किमपि भवेत्, अनेन कारणेन लोपः भवति खलु। केवलम् अहं सः लिखामि, तत्र विसर्गस्य लोपः न कर्तुं शक्नोमि, तत्परं किमपि भवेत्। सः, तस्मात् परं ह्रस्व अकार विहाय यत् कोऽपि स्वरः अथवा व्यञ्जनं भवेत्, तस्मात् एतस्य लोपः जातः, विसर्गस्य लोपः जातः। When you say, you have to always keep this in mind, then visargasya lopa bhavat, parantu kena karanena bhavat. There has to be some condition that it has become a lopa, right? So here saha and eshaha, apart after that, if hrasva swara bhavati, hrasva akara kevalam tatra lopa na bhavati, parantu hrasva akara vihayat kopi swara athva vyanjanam bhavati, tatra विसर्गस्य लोपः भवति। श्रोतसि
श्रोतसि उद्दाम दिग्गजे अत्रापि श्रोतसि उद्दाम यण् सन्धि भवति। उत्तमम्। धन्यवादः। सशापो न त्वया राजन् न च सारथिना श्रुतः नदत्या आकाशगङ्गायाः स्रोतसि आकाशगङ्गायाः अधिकं स्रोतसि अन्यस्मिन् सन्धिः न भवति वा? म्यूट् अस्ति भगिनि। शापो न त्वया अत्र विसर्गस्य उत्वम् अनन्तरं गुणसन्धि भवति। उत्तमम् उत्तमम्। अत्रापि एका सन्धि अस्ति। अत्र नदत्या आकाशगङ्गायाः अधिकं स्रोतः स्रोतसि अत्र सकारादेश भवेत्, विसर्गस्य विसर्गस्य सकारादेश भवेत्। सकारादेशः भवति। अस्तु महोदय। उत्तमम्। This is an optional sandhi, so it is not written, but when we are pronouncing it, we should keep in mind that there is a sandhi here. Okay, सर्वे अवगन्तुं शक्नुवन्ति वा? दक्षा भगिनी महोदय अन्म्यूट् भूत्वा वदतु। महोदय एकनिमिषं। हाँ, शा इज दीर्घ, या बिकॉज इट हैज गॉट आ। हाँ, आकाश आकार भवति, सो सकारः तो भवति एव। आकाश विसर्गस्य परे आकार भवति, तत्र ह्रस्व आकार भवति अथवा अन्य कोऽपि मृदुव्यञ्जनं भवति, तत्र विसर्गस्य लोपः भवति। लोपः न भवति, हाँ लोपः भवति, सॉरी क्षम्यतां। बालकाः गच्छन्ति, बालकाः गच्छन्ति, अत्र पश्यतु गच्छन्ति गकारः अस्ति, अत्र मृदुव्यञ्जनं, तत्र बालका गच्छन्ति भवितव्यम् अत्र सन्धि कृते। परन्तु अत्र तु स्रोतसि अत्र तु मृदुव्यञ्जनं नास्ति, कर्कशव्यञ्जनम् अस्ति, उष्माणः अस्ति खलु सकार। अनेन गङ्गायाः तत्र विसर्गस्य स्थाने सकारादेशः भवेत्। दिस् इस् आल् स श एंड मूर्धन्य शकार सारो विकल्पेन आगच्छति। So that is why it has not been written here, but we at the time of Parayanam we do generally. Okay, is there any question here? Daksha Bhagini, प्रश्नः आसीत् वा? तो स्रोतसि उद्दाम उद्दाम दिग्गजे। स्रोतसि उद्दाम दिग्गजे, इकार उकारयोः मेलनं भवति। इकार कौन सी संधि हुई? इकार उकार। अन्य कोऽपि मा वदतु कृपया। ज्ञान संधि। हाँ, इको यण अची सूत्र है, इक वर्ण है, उसके बाद में कोई भी स्वर होने से यण संधि होगी। इको यण अची। अस्तु, अग्रे सरामः। एतस्मिन् कोऽपि सन्देहः नास्ति खलु? आम् आम् आमां मध्ये सन्देहः अस्ति वा नास्ति? सन्देहः नास्ति महोदय। नास्ति नास्ति। अत्र पश्यन्तु। हाँ, वयं अर्थं बोधयामि, चिन्ता मास्तु। आदौ उपरि उपरि वयं किं द्रष्टुं शक्नुमः, एतस्य तस्य एव वयं परिशीलनं कुर्मः। सः शापः न त्वया राजन् न च सारथिना श्रुतः नदति आकाशगङ्गायाः स्रोतसि उद्दाम दिग्गजे। संधि शापः अधिकं न, विसर्गस्य उत्वं गुणादेशः। नदति अधिकम् आकाशगङ्गायाः, यण् सन्धि, नदत्याकाशगङ्गायाः। स्रोतसि अधिकम् उद्दाम दिग्गजे, यण् सन्धि। अत्र विसर्गस्य लोपः इति भवति, मया न लिखितमस्ति, अत्र लिखामि।
महोदय फस्ट् लैन् मध्ये अपि अस्ति महोदय तापः अधिकं न अस्तु अवगन्तुं शक्यते वा सर्वे? आम् महोदय सामान्यार्थं पश्यामः। हे राजन् दिलीप, आकाशे दिवसुरनद्याः उत्कटे प्रवाहे दिग्गजाः मज्जन्तः आसन्, स्नानं कुर्वन्तः आसन्। तदा तेषां महान् कलकलशब्दः श्रूयते स्म। कलकलशब्दः श्रूयते स्म। तस्मिन् शब्दे कामधेन्वा प्रदत्तः शापः भवतः सारथिना च न श्रुतः इति। अवगन्तुं शक्यते वा? यत् कुत्रापि सन्देहः अस्ति चेत् कृपया पृच्छतु। अस्तु। हे राजन् दिलीप, आकाशे दिवसूर्यनद्याः उत्कटे प्रवाहे दिग्गजाः मज्जन्तः आसन्। दिग्गजाः, so we say celestial elephants, disham gaja. So 8 disha, 8 direction of 8 elephants. So te अस्याम् आकाशगंगायां स्नानं कुर्वन्तः आसन्। ते महान् कलरवः कुर्वन्तः आसन्, महान् ध्वनिं ते कुर्वन्तः आसन्। पुनश्च आकाशगंगायाः स्रोतः अपि महान् ध्वनिः, महती ध्वनि उत्पाद्यते। अनेन अयं शापः त्वया न श्रुतः इति वसिष्ठः वदति। यतस्त्वं मा तिरस्करोषि अतः तव सन्ततिः मत्सन्ततेः आराधन विना न संपत्स्यते इति कामधेन्वा दत्तः अयं शापः कथम् अस्माभिः न श्रुतम् इति आह। हे राजन्, कामधेन्वा प्रदत्तः स शापः त्वया वा तव सारथिना वा न श्रुतः, यतः सुरनद्याः उत्कटे प्रवाहे क्रीडार्थम् अथवा स्नानार्थम् आगतानां शृङ्खलाभ्यः उद्गतानां दिङ्गङ्गानां महत्कलकलध्वनिः शब्दायमानः आसीत्. So there is a little bit of literature language, literatic, poetic language used here. इत्यस्तं मां तत्तं तिरस्करोषि, पूर्वस्मिन् श्लोके अस्माभिः दृष्टम्, अवजानासि यस्मात् अतस्ते न भविष्यति. सो यावत् पर्यन्तं त्वं मम सन्ततेः आराधनां न करोषि तावत् पर्यन्तं तव अपि सन्तानः न भविष्यति इति सुरभिः शशाप, दिलीपं शशाप इति वसिष्ठः वदति। कदाचित् दिलीपस्य मनसि एतदपि सन्देहः स्यात्, मया केन कारणेन न श्रुतः शशाप। यदा सा दत्तवती आसीत् मया निश्चयेन श्रोतव्यं, परन्तु कदाचित् न श्रुतः केन कारणेन, तस्य मनसि एव इच्छा, तेन न उक्तं, परन्तु वसिष्ठः त्रिकालदर्शी आसीत्। सः जानाति यत् दिलीपस्य मनसि कदाचित् एषः प्रश्नः आगमिष्यति। अनेन सः पुनः तस्य समाधानम् अपि वदति। कदाचित् कारणेन इतस्मात् कारणात् त्वया न श्रुतः इति वदति। आङ्ग्लभाषायां neither by you nor your charioteer was this imprecation heard being pronounced. The shapa which was uttered by Surabhi Kamadhenu was not heard by you or your charioteer. As the stream of the celestial Ganges was then in tumultuous uproar on account of the elephants of the quarters sporting wantonly in it. So we say Gaja Snanam, Gajamajjanam और क्रीडा गज क्रीडा ये ते कुर्वन्तः आसन्। एतेन त्वया अयं शापः न श्रुतः इति वसिष्ठः दिलीपं ज्ञापयति। एतस्मिन् सन्देहः नास्ति वा? एतावत् पर्यन्तं सरलाः श्लोकाः एव भवन्ति अत्र।
भवान् अन्वयार्थं पश्यतु। वदतु भगिनि। दीवः इत्यस्य किं? दिक् दिक् दिशा। दिक् सः कामधेन्वाः प्रदत्तः, सः शापः केन केन प्रदत्तः अथवा कया प्रदत्तः? कामधेन्वा प्रदत्तः शापः। शापः आक्रोशः त्वया दिलीपेन न श्रुतः न आकर्णितः। महोदय न भावार्थः मध्ये लास्ट् लैन् पुनरेकवारं वदतु महोदय। शृगालस्य शृगाल नास्ति, शृङ्खला। शृङ्खला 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 इत्युक्ते रज्जु, दाम, बन्धनात् बन्धनात्। बन्धनात् अस्तु महोदय। उद्गताम्। सी दिस इज उद्दामान इज अ शब्द। उद्दामन, दामन इत्युक्ते रज्जु, उद्गति उद्गच्छति दामना. It also that the elephants which were freed without having any inhibition, without any bandhana, and accordingly they were having bath in that Akasha Ganga. So when you are not been bound by any, say for example, here not particularly as a rajju in sense, but in whatever be our, say for example, some will say, what will the people say if I sing loud or if I talk loud? But they were not worried about all this bandhana of society or anything. So they were happily doing whatever they wish to do. And sometimes I take a very good example. Sometimes we in the bathroom, there are very good bathroom singers. You know, they when they come out, they hardly can sing, but in the bathroom they are happily singing away to glory. So here also is the same thing. So they are having a bath and they are singing to the glory without whoever who is listening or whatever disturbances others are having, they are not worried. So bandhana muktaha te snanam kurvantaha, what they say, trumpeting when they are. So accordingly, the loud noise was created, loud uproar was there. Once for one part, which is Akash Gangayaha Pravaha ध्वनिं कुर्वन् आसीत्, पुनश्च ये दिग्गजाः अपि ध्वनिं कुर्वन्तः मज्जन्तः आसन् इति वदति। अवगच्छन्ति वा? आं महोदय। अस्तु। न च सार्थिना श्रुतः, न च सुतेन श्रुतः, सार्थी सुतः। नदति सति, शब्दायमाने सति, शब्दायते इति कश्चित् what I say, kyang pratyayanta dhatu. So there are some sanadi dhatu which can be made by attaching a pratyaya to a dhatu, to a shabda, right? Here is a naam. Shabda is a naam pada. So how we are making a shabdayate out of it? So we are attaching a pratyaya called sanadi pratyaya, kang pratyaya, and with that we are getting a dhatu shabdaya, and then we are adding, it will be a atmanepadi dhatu shabdayate, it will be a rupam. So similarly, for example, if I say atmanam putram ichhati, in the Tadhita class we have learned this. Atmanam putram ichhati, one who wants son or daughter, son for himself. So putram, putra adhikam kyacha. So this is a kyacha iti tattita pratam. So putrayati, it is a word, it is a kriyapadam. Saha putrayati, so atmanam putram ichhati, he wishes a son for himself. This type of freedom we have in Sanskritam. So we can attach a particular pratyaya to a shabda or a dhatu to make it a totally new dhatu or new shabda altogether. So we'll gradually study that. Akasha Gangayaha Suranadyaha Swarga Ganga Srotasi. Srotas iti napunsaklinga shabda tasya saptami vibhakti pravahe, jala pravaham,
उद्दाम दिग्गजे। नाउ सी दाम इति श्रृंखला अथवा रज्जुः बन्धनं यत् किमपि बन्धनं स्यात्। उद्दामानः बन्धनात् मुक्त उद्गताः। अत्र रज्जु नास्ति, श्रृंखला नास्ति, परन्तु बन्धनमुक्ताः ते। निर्बाधं जलप्रवाहे क्रीडन्तः गजाः। So this is the meaning in this sense. But actually uddama means which has been freed from a bandhan. उद्दामानः बन्धनात् उद्गताः निर्बाधं जलप्रवाहे क्रीडन्तः गजाः। उद्दाम दिग्गजे यस्मिन् जलस्रोतसि उद्दामानः दिग्गजाः सन्ति तादृशे जलाशये अथवा नद्याम्। अवगन्तुं शक्नोति वा? संशयः अस्ति चेत् पृष्टव्यः। अस्तु। So how this word come? Uddam diggaje. There are three words. Dama is a bandhana. Which of is the bandhana? When we are attaching a prefix called ut. So ut dam. So udgata damnah. Sashti daman iti shabda napunsak linga nakaran shabda. Naman shabda like. So here it is a napunsak linga shabda. Or when it has been attached diggajaha. So these are pullinga shabda to the elephant. So this will come as pullinga shabda. So nakaranta atman shabdavat bhavati. Atma atmanau atmanah. Yatohi daman damani damani. So this is the actual nama namani namna namani iti rupam bhavet. परंतु यतो हि अत्र विशेषण रूपेण आगच्छति तत्र यदा वयं तस्य समासं कुर्मः तस्मिन् समये तस्य रूपं परिवर्तते। अस्तु। तर्हि यतो हि नपुंसकलिङ्गे अस्ति परन्तु अस्मिन् सन्दर्भे पुल्लिङ्गपदं भवति। आत्मन् इति शब्दवत् आत्मा आत्मानौ आत्मनः तादृशमेव उद्दामानः भवन्ति। अस्तु। उद्दामा उद्दामानौ उद्दामानः। अस्तु। वाक्यविश्लेषणं विभक्ति अस्ति इति अस्माभिः अध्याह्रियते। क्रियापदं विभक्तिः संबोधन प्रथमा राजन् दिलीप। प्रथमा विभक्तौ शापः सः श्रुतः। तृतीया विभक्तौ सारथिना त्वया। षष्ठी आकाशगंगायाः। सप्तमी नदति स्रोतसि उद्दाम दिग्गजे। अव्ययं न च। अस्तु। अत्र वयम् आकांक्षाक्रमः पश्यामः। सो अत्र श्रुतः अस्ति अथवा श्रुतः अस्ति। केन कारणेन श्रुतः नास्ति? अत्र प्रतिषेधः अस्ति तर्हि वयम् आदौ एव स्थापयामः आकांक्षाक्रमे यदा वयं कुर्मः चेत्। राजन् इति सम्बोधनम् अस्ति चेत् प्रथमम् एव वयं कुर्मः। न श्रुतः अस्ति अथवा श्रुतः आसीत्। केन कारणेन? केन न श्रुतः अथवा कः न श्रुतः? सः न श्रुतः। पुनः कः सः? शापः न श्रुतः। केन न श्रुतः? त्वया दिलीपेन। पुनः केन न श्रुतः? सारथिना श्रुतः। कदा न श्रुतः? नदति सति। अत्र सत्सप्तम्याः प्रयोगः भवन्तः जानीयुः। कस्मिन् नदति? स्रोतसि। स्रोत में आवाज में जो प्रवाह होता है उसका आवाज में इतना जोर से आवाज था और उसमें जो दिक्पाल जो थे, जो हाथी थे, वो नहाते समय इतना जोर जोर से चिंघाड़ते थे। उसके आवाज में तुमने या फिर तुम्हारे सारथी ने ये शाप का जो शब्द हुआ वो आपने नहीं सुना। वो एग्जाम्पल भी दे रहा है।
केन कारणेन भवता न श्रुता? महोदय श्रोतसि सन्देह इति स्त्रीलिङ्गम् आर् नपुंसकलिङ्गपदं न, महोदय? नपुंसकलिंग सप्तमी विभक्ति। मया पूर्वमुक्तं खलु नदति श्रोतसि इति सत्सप्तम्याः प्रयोगः अत्र। अस्तु आकाशगङ्गायाः स्रोतसि उद्दामदिग्गजे नदति सति। अस्तु महोदय। Srotasi, how does it split? Is it from Srava? श्रोतस् श्रोतस् सकारान्तशब्दं। सकारांत शब्द। श्रु श्रवणे इति धातु। Shravana dhatu. Okay. श्रु श्रु शृणोति इति धातु। Srotasi, परंतु अर्थः तो प्रवाहे. Shru, there are two, not Shravane, there are Shru, there are Dirgha Shruka. Okay. I will wait there. Okay. I have also not taken down. Thank you. Sorry, beginning. He Rajan, Uddama Diggaje, Akasha Gangaya Srotasi, Nadati Sati, Saha, Shapaha, Tvaya na Shrutaha, Sarthinacha na Shrutaha. I think Sarati, Shru Dhatu Asti, Shru. Tasmat Sarati. Sarati. Shru Dhatu, not Shru Dhatu, Shru Dhatu. Shru. Sarati iti Sutaha is like plus Krita Pratyaya and then again Tasya. Sakaranta Shabda. Astu. व्याकरणंशाः समासश्च वयं पश्यामः। सः तकारान्त तद् सर्वनाम शब्दः पुल्लिङ्ग प्रथमा एकवचनम्। अस्तु शापः वदतु। शापः पदस्य विवरणं करोतु। शापः अकारान्तः पुल्लिङ्गः प्रथमा विभक्ति एकवचनम्। अत्र शप अधिकं घय इति प्रत्ययस्य प्रयोगेन शाप इति पदस्य निर्माणं भवति। शाप शप शपति and this is शप धातुना सह घय इति प्रत्ययस्य योजनेन शाप इति प्रातिपदिकं निर्मीयते। न अधिकं च अव्ययं त्वया तकारान्त सर्व युष्मश्रुत त्वया तृतीया विभक्ति एकवचनम्। उत्तम उत्तम। राजन नकारान्त न अन्येभ्यः अपि अवसरं ददातु। धन्यवादः। रीटा भगिनी वदति वा? किं वदामि भवान्? राजन इत्यस्य पदस्य विवरणं करोतु कृपया। हे राजन् उद्दाम दिग्गजे। राजन इत्यस्य पदस्य विवरणं कर्तव्यम्। राजन शब्दને કેવી રીતે કહેવાય? રાજન શબ્દ એટલે શું? સંબોધન સંબોધન। હા તો બોલો। राजा शब्द राजा इति कोऽपि शब्दः नास्ति। राजन् राजन शब्दस्य संबोधन अन्तः कः? नकारान्त हलन् शब्दः संबोधनार्थे हे राजन्। नकारान्त पुल्लिंग शब्द संबोधन प्रथमा एकवचनम्। So when I say एकवचन, when I say शब्दस्य विवरणं करोतु अन्त विभक्ति वचनं वक्तव्यम्। राजन सारथिना सारथिना सारथी शब्दः न इदानीं मैथिली भगिनी इदानीं वदति वा? Mahodaya, I think this is a little advanced for me. I would like to listen, Mahodaya, because I am just now doing my Siksha. No. See, this is a very easy shabda. I am not asking you difficult thing. It's a very easy shabda, like Rushi shabda. Now you just guess and do.
You know Rushi Shabda, right? Yes, yes, yes. So you try Ukaranta guess. pulling, Ukarantah pullinga. हाँ, Rishi kutra agachati. Rishi, now Rishi, I don't know, Mahodaya. No, I don't know that Shabda, Mahodaya. Sorry, Mahodaya. Chinta. But No, is it okay if I attend the classes to listen to it? Is it okay with you, Okay, Mahodaya? perfectly all right. Rushi, Ikaran, pulling Shabda. I will pick it up. Don't ever think that you have committed a crime by joining this. I just want to participate, that everyone should participate in the class. So accordingly. अन्य कोऽपि वक्तुम् इच्छति वा? अहं वदामि वा महोदय? वदतु सत्या भगिनी। सारथिना, सारथिः इकारान्त पुल्लिङ्ग सारथि शब्दस्य तृतीया एकवचनमस्ति महोदय। उत्तम। धन्यवादः। समझ में आया मैथिली जी आपको? सारथी शब्द है, उसकी तृतीया विभक्ति एक वचन। महोदय। श्रुतः, दक्षा भगिनी, श्रुतः अनम्यूट करो तो। श्रुतः श्रुतः ओ कृदंत है ना ऐसे तो। आप हमको मत पूछिए, मैं आपको पूछ रहा हूँ। आप हमको पूछ रहे हैं। श्रु धातु अस्ति। सबसे पहले श्रु धातु को बाद में देखेंगे। सबसे पहले इसका लिंग, वचन और विभक्ति बताइए और अंत बताइए। श्रुतः जो मैंने आपको पूछा, उसका अंत क्या है, विभक्ति क्या है, वचन क्या है? अकारांत पुल्लिंग प्रथमा विभक्ते है एक वचने। हाँ, ये परफेक्ट हो गया आपका। अब उसको धातु में कौन सा प्रत्यय जुड़ा हुआ आप बताइए। त प्रत्यय। हाँ, कौन से धातु में? श्रु धातु। श्रु धातु कत प्रत्यय। उत्तम। श्रु श्रवणे इति धातोः कत प्रत्ययः। ठीक है। अकारांत श्रुत शब्दः पुल्लिंग प्रथमा एक वचनम। ये कृदंत शब्द है। ये देखिए, कृदंत शब्द भी कहाँ से आया? देखिए, हम लोग कृत प्रत्यय जोड़े, धातु से कृत प्रत्यय बनाए तो ये नाम पद हो गया। उसमें आप सुप प्रत्यय लगाएंगे तो पूरा नाम पद से आप पूरा 7 विभक्ति में आप जोड़ सकते हैं, है ना। अभी पहले हम लोग ने शब्द, जो शब्द आए थे, हम लोग क्रियापद बनाए थे। वो शब्द वो भी नाम पद से था, उससे हम लोग क्रियापद बना दिए। और यहाँ पर जो क्रियापद था उसको हमने नाम पद बना दिया। केवल हम लोग ने चेंज किया, सफिक्सेस चेंज करके हम लोग ने बना दिया। सो दिस इज द वेराइटी और द डेप्थ ऑफ अ संस्कृत लैंग्वेज। फॉर ईच धातु और नाम पद यू कैन क्रिएट मिलियंस ऑफ वर्ड्स। अस्तु। नदति कोऽपि प्रयत्नं करोतु। अहं वदामि वा महोदय? हाँ, वदतु। नद धातु शत्रु प्रत्यय नदन सप्तमी विभक्ति सति सप्तमी। सप्तमी विभक्ति एव। अणद इति धातु अशब्दे अद अव्यक्ते नद। अणद इति मूल धातु अस्ति णद, तस्य अर्थः अपि अस्ति अव्यक्ते। लट् लकारे नदति, परन्तु अत्र नदत् इति प्रातिपदिकं भवति, तस्य सप्तमी नपुंसकलिंग शब्द, सप्तमी विभक्ति एक वचनम। नद अधिकम शत्रु प्रत्यय। आकाश गंगायाः इजी अस्ति, इदानीं वक्तुं शक्नोति। दक्षा भगिनी वदतु। आकारांत स्त्रीलिंग। न रीटा भगिनी नहीं। गंगा वो इकारांत स्त्रीलिंग शब्द है। आकाश गंगा इकारांत। आकाश गंगा यहाँ गंगा इसे स्त्रीलिंग शब्द है गंगा। हाँ, स्त्री तो है, लेकिन आपने इकारांत बोला। सॉरी आकाश गंगा गंगा। अंत क्या है? अंत क्या है? आकारांत स्त्रीलिंग शब्द, एक वचन है। षष्ठी एक वचनम। उत्तम। देखिए, आकाश गंगायाः
ये हम लोग ने किया है. Ganges flowing down from the sky or flowing in the sky, depending on the situation. Akasha pathvahini ganga tasyaha. So this is a madhyam pad lopi samas. Akasha pathvahini ganga tasyaha. So madhyam pad lopi samas, or it can be taken in the different context as akashasya ganga. There are two different contexts depending on the situation, because samasas are always contextual. You cannot have a particular word that it can be this only, it cannot be any other thing. No, that always depends on the context. Akasha pathvahini ganga tasyaha madhyam padlopi samasa uta akashasya ganga षष्ठी तत्पुरुष समास. महोदय आकाशे गंगा इति न वक्तुं शक्यते वा महोदय? आकाशे गंगा, आकाशे गंगा भवति, but we cannot आकाशे गंगा भवति प्रवहति, but we cannot establish a relation between these two. आकाशे गंगा प्रभवति और यो आकाशे से उद्भवति प्रवहति. So आकाशे गंगा, we cannot, it doesn't mean here. So it has been आकाशस्य गंगा, आकाश की गंगा जैसे हम लोग हिंदी में बोलते हैं. आकाश में गंगा नहीं बोलते शायद हम लोग, तो हिंदी में है, जो शायद मेरी हिंदी इतनी अच्छी नहीं है, जो भी हिंदी जानते हैं वो मुझे करेक्ट करें क्या. शायद आकाश में गंगा शायद नहीं बोलते हम लोग, आकाश की गंगा या आकाश से बहने वाली गंगा ऐसा बोलने. आकाश की गंगा ही उचित. हाँ, आकाश की गंगा. अब स्रोतसी का वदति रीता भगिनी वदतु. न भवत्या उक्तवती खलु रीता भगिनी. स्रोतसी. हाँ, कुत्र नास्ति, मया पृष्टं. स्रोतसी. स्रोत सकारांत पुल्लिंग शब्दः न. हाँ, पुल्लिंग नास्ति. पुल्लिंग nothing, napusakling then. If not pulling napusak, it is certainly not striling nasti. अस्तु. इति सकारांत शब्द प्रातिपदिकम, नपुंसकलिंग शब्द सप्तमी एकवचन. उत्तम. स्रोतस् इति नकारांत शब्द, सकारांत स्रोतस् इति शब्द नपुंसकलिंग सप्तमी एकवचन. Now comes the, वो तपस जैसा चलता है. तपस. हाँ, तपसी, तपह तपसी तपांसी जैसा हुआ. ये स्रोतः स्रोतसी स्रोतांसी. स्रोतः स्रोतसी स्रोतांसी. उद्दाम दिग्गजे. Now this is a samasta padam, as I explained. Dama ityukte shrunkhala और रज्जुः और बंधनम. दामन इति प्रातिपदिकं भवति. दामन शब्द नपुंसकलिंगे भवति. उद्दामानः. दाम्नः उद्गताः यैः ते. दाम्नः रज्जुः बन्धने, बन्धनात् मुक्ताः. उद्गताः इत्युक्ते मुक्ताः. यैः ते बन्धनरहिताः. दिग्गजाः दिशां गजाः. दिस इज आल्सो ए षष्ठी तत्पुरुष समास. दिग्गजाः. उद्दाम दिग्गजे. उद्दामानः दिग्गजाः यस्मिन् तत्. नाउ चेंजिंग द होल situation totally. Uddamah uddamanah diggajaha. So now first we have defined uddama diggajaha. So that elephants which are free from all the bandhanam. Now what we are describing here is the srotah or the pravaha, right? So uddama diggaje yasmin tat pravaha, yasmin saha pravaha अथवा यस्मिन् तत् स्रोतः अथवा जलाशयः अथवा अत्र आकाशगंगायां. सो उद्दामानः दिग्गजाः यस्मिन् तत्. उद्दाम दिग्गजं तस्मिन्. उद्दाम दिग्गजे बहुव्रीहि समास. This is a beauty of samasa, samastapadam, and this sandhi and samasa, and the more you go and the more you learn, I mean the more you have been flabbergasted or really was overwhelmed by this, the vastness of this language. Mahodaya,
एक संशयः अकारान्तः अत्र नपुंसकलिङ्ग सप्तमी एकवचनम् इति तत्र भवति बट यू टोल्ड इट इज पुल्लिङ्गं बिकॉज ऑफ गजा. No, this is diggaja, diggaje. Now this is a gaja is a this is uddama diggaje is the visheshana of srotas. Now the changing the now what I was trying to do. Let me first clear. Let me first clear. So what I told you is uddama diggaja. Please concentrate on this. Uddama and diggaja. So uddama was the visheshana of the diggaja, right? Not the uddama diggaje, whole word. Uddama was the visheshana of diggaja. Diggaja is a pulling shabda. Now the whole uddama diggaje is a totally a different padam, samasta padam, bahuvrihi samasantam, that will define that srotasi. Okay, that's why you are writing napumsakalingam. Exactly. Srotas iti shabdasya visheshanatvena agachyati. Atra avagatam mहोदय. So when we are doing a samastapadam, always contextual. When it becomes tatpurusha samasa, when it becomes karmadharaya, and when it becomes bahuvrihi, it is very difficult to understand. We have to be very careful in what we are describing. Okay. Uddama diggaje. सर्वे अवगन्तुं शक्नुवन्ति खलु? एतस्मिन् कापि शङ्का नास्ति? न महोदय. एकवारं वयं भवान् उद्दामानः उद्गताः दाम्नः यैः ते बन्धनमुक्ताः. तो दिस तृतीया बहुवचनं न सप्तमी दिग्गजे, सप्तमी दिग्गजा सप्तमी. नहीं सती सप्तमी का प्रयोग है. दिग्गजे न उद्गमानः इति उद्दामान इति शब्द भवति पुल्लिंग शब्द. हाँ तो तत्र सप्तमी नहीं अत्र सप्तमी प्रत्यय शानच नहीं एक मिनिट 1 मिनिट. हाँ उद्दमानः कुत्र अस्ति? हाँ 1 second. So this is not a shanach pratyaya. Shanach is attached to a dhatu. उद्दामानः समस्तपदम. उद्दामानः दाम्नः उद्गताः यैः ते. तो उद्दामन इति प्रातिपदिकं भवति नकारान्त पुल्लिंग शब्द. यथा आत्मन, आत्मन शब्दवत् भवति आत्मा, आत्मानौ, आत्मानः. प्रथमा बहुवचन. और तृतीया विभक्ति यही ते. न यही ते इन बहुव्रीहि समास. This is in bahuri samasa. बन्धनरहिताः उद्दामानः. ओके धन्यवादः. Mहोदय, can you go back to that word nadati, because there was something like avyakta, so it looks like a nad. How it is avyakta? No, this is how it is there in the dhatu patha. Avyakte, that is just a loud noise without speaking anything. Now, when there is a knock, जैसे we have a vaktyayam vyachi, vada vaktyayam vachi. So when you are speaking something, so that like a shabda, but here it is just a roar, right? The sound coming from a roar or thunder. It doesn't have any shabda in it, but just the sound. Okay. So this is why it is nadati, avyakte. अस्तु अग्रे गमिष्यामः. एकोनअशीतितमः श्लोकः. पूजार्हाणाम् अपूजनं श्रेयः रुणद्धि इति वदति. इप्सितं तदवज्ञानाद् विद्धि सार्गलमात्मनः
प्रतिबध्नाति हि श्रेयः पूज्यः पूजाव्रतिक्रमः इप्सितं तदवज्ञानाद् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूज्य पूज्यावतिक्रमः इप्सितं तदवज्ञानाद् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूज्य पूजाव्यतिक्रमः। अवगन्तुं शक्यते वा? आम्। वदतु गायामि? एकवारं। गायतु। इप्सितं तदवज्ञानात् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेय पूज्य पूजा व्यतिक्रमः। उत्तम उत्तम। भवानी भगिनी एकवारम्। आं महोदय। इप्सितं तदवज्ञाना विद्धिः, क्षम्यताम्, ईप्सितं तदवज्ञानाद् विद्धि This is an anushtup chandah. Anushtup chandah, you break in 8 varna after the 8 varna. Right? Oh, what is the 8th varna here? Ipsitam tadabhajnanat viddhi sargalam atmanah. ईप्सितं तदवज्ञानाद् विद्धि सार्गलमात्मनः। ईप्सितं तदवज्ञानाद् विद्धि सार्गलमात्मनः। अस्तु महोदय, अस्तु, क्षम्यताम्। ईप्सितं तद्वज्ञानाद् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूज्य पूज्याव्यतिक्रमः। पूज्य पूजाव्यतिक्रमः। उत्तम। सत्या भगिनी। धन्यवादः। Two Satyas are there. Which Satya? Satya Devi. अस्तु। ईप्सितं तदवज्ञानात् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूज्य पूजाव्यतिक्रमः। उत्तम। इदानीं सत्यासि भगिनी। धन्यवादः महोदय। ईप्सितं तदवज्ञानात् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूज्य पूजाव्यतिक्रमः। उत्तम। धन्यवादः। अन्य कोऽपि वक्तुम् इच्छति वा? अहं वदामि। नमस्कारः सुब्बाराव आण्टी। नमस्कारः सुब्बाराव महोदय, स्वागतमस्ति भवतः। वदतु। ईप्सितं तदवज्ञानात् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूज्य पूजा व्यतिक्रमः। पूज्य पूजा व्यतिक्रमः। उत्तम। अहं वदामि वा? कामेश्वरी भगिनी वदतु। सम्यक् न दृष्टति। ईप्सितं तदवज्ञानात् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूज्य पूजाव्यतिक्रमः। उत्तमम्। अत्र पश्यतु, पूर्वं बहुवारं मया उक्तमस्ति, यथा यथा अनुस्वारस्य परे यत् वर्गीयव्यञ्जनः भवति तत्तत् वर्गीयव्यञ्जनस्य पञ्चमवर्णस्य उच्चारणं भवेत् अनुस्वारस्य। अत्र इप्सितम् इति अस्ति खलु, तदनन्तरं किम् अस्ति? तदवज्ञानात् तकार अस्ति, तवर्गस्य पञ्चमवर्ण किं भवति? नकार। त थ द ध न। अनेन इप्सितं तदवज्ञानाद् विद्धि सार्गलमात्मनः। अहं शक्नोमि वा महोदय? वदतु। मैथिली। ईप्सितं तदवज्ञानात् विद्धि सार्गलमात्मनः
प्रतिबध्नाति हि श्रेयः पूज्य पूज्या व्यतिक्रमः। उत्तमम्। श्रेयः पश्चात् पवर्गस्य वर्णः अस्ति चेत् श्रेयः उपद्मानीयः भवेत्, उपद्मानीयः भवेत्। चेत् फ उच्चार भवति न? वदतु वदतु। पूज्य, अत्र श्रेयः श्रेयः पूज्य पूज्या व्यतिक्रमः। पूज्य पूजा व्यतिक्रमः। उत्तमं। सम्पूर्णं श्लोकं वदतु एकवारम्। इप्सितं तव तव नास्ति अनाद् वृद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूज्य पूजा व्यतिक्रमः। अन्य कोऽपि विवक्षति? अस्तु। अत्र किम् उक्तमस्ति? ईप्सितं तदवज्ञानात् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूज्य पूजा व्यतिक्रमः। अत्र तद अज्ञानात् अवज्ञानात्, अवज्ञानात् इत्युक्ते तस्याः अवज्ञानात् तव आत्मनः ईप्सितं सार्गलं भवति इति विद्धि। सार्गलम् इत्युक्ते स्टॉपेज, हिंडरेंस। सार्गलं यथा वयं द्वारस्य पुरतः वयं सार्गलं स्थापयामः खलु। So it is called a bolt, something like a bolt which stops the door from opening. So it is like that, bolt or something similar to it. So because of that anadaram yat tvaya kritam ipsitam tava ipsitam yat tvam aptum ichhasi iti किंचित सार्गलं भवति, स्टॉपेज तस्मिन् आगच्छति. So now this is a अर्थांतर न्यासः अलंकारः. ये अलंकारः पठितवन्तः. अलंकारः एकस्मिन् पद, so one padam is telling a general phrasing. प्रतिबध्नाति हि श्रेयः पूज्य पूजा व्यतिक्रमः. This is a German line. So if you don't do the honor or respect to the person who is the worthy of getting respect, your kalyanam or shreya is pratibadhati, is stopped or it getting hindered. Similar, this is a samanya vakyam. Now he is giving an example. So he is most specifying that ipsitam tadavajnanat. So because you have done the anadara avajna, तस्याः अवज्ञाः त्वया क्रियते, अनेन आत्मनः इप्सितं तव इप्सितं यत् त्वम् इच्छां करोषि, यत् मम पुत्रः भवेत् इति सार्गलम् अभवत्. So it has been stopped or तस्य रोधनं रुद्धि इति अभवत्. So this is a अनेन beautiful श्लोकः. इप्सितं तदवज्ञानाद् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूज्य पूजा व्यतिक्रमः. प्रतिबध्नाति हि श्रेयः इत्युक्ते कल्याणः तव, यत् किमपि इच्छसि मनसि कल्याणः तव न भविष्यति. केन कारणेन न भविष्यति? तस्याः अनादर अवज्ञा त्वया कृता. अनेन कारणेन तस्य तव यत् इप्सितम् अस्ति, त्वं पुत्रम् इच्छसि खलु, तव इप्सितं तव न लभ्यते, त्वया न लभ्यते इति वदति. सार्गलं किञ्चित् बाधा आगच्छति. अनेन सः किं करणीयम् इति वसिष्ठः अग्रिमे श्लोके वदति. अत्र कोऽपि वक्तुम् इच्छति वा? अग्रे सरामः. एकवारं वदतु. श्लोकमेव वा? आम्, श्लोकम्. ईप्सितं तदवज्ञानात् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः
पूज्य पूजा व्यतिक्रमः। उत्तमम्। ये पूज्याः सन्ति यदा तेषां पूजां वयं न कुर्मः अनेन अस्माकं श्रेयः अपि प्रतिबध्नाति इति अस्मिन् श्लोके कविना उक्तम्। Here it is saying, but basically it is what Kavi Kalidasa is saying. So if we don't do whatever the other people are deserve to get our respect and honor, if we don't do that, if we don't give them the desired respect and honor, our Shreya will be Pratibadnati or our Unapti. So our sometimes astrologer, we say, no, why we are stuck up in something and something is not happening, something is good not happening to us. So the astrologer gives us something that kadachit tava pitudoshaha bhavati tena karanena kinchit avarunakti. So ye पूज्याः सन्ति तेषां पूजा करणीया इति अस्माकं शास्त्रेषु अपि उल्लिखितम् अस्ति। अवगच्छन्ति वा सर्वे? इदानीं पदच्छेदः को कः करोति? अहं करोमि वा? हाँ, करोतु। ईप्सितं तदवज्ञानात् विद्धि सार्गलम् आत्मनः प्रतिबध्नाति हि श्रेयः पूज्य पूजा व्यतिक्रमः। उत्तमम्। अत्र किञ्चित् इको भवति, म्यूट् कुर्वन्तु। महोदय, प्रतिध्वनि भवति। हाँ, प्रतिध्वनि आगच्छति, कृपया म्यूट् कुर्वन्तु। इदानीं सन्धिविषये वदतु भगिनि। जश्वसन्धि तदवज्ञानात्। आदौ एकमेकं कृत्वा वदतु। तदवज्ञानात् तत् अगेन् एको भवति महोदय। सर्वान् म्यूट् करोमि वा? I have muted everyone. Those who wish to speak can unmute and then speak. अस्तु महोदय। ओके। इदानीं वदतु। तदवज्ञानात् समस्तपदं तत्र सन्धि नास्ति इति मन्ये। केन कारणेन सन्धि नास्ति? अत्र तु इदानीमेव उक्तवती भगिनी, जष्ट्वसन्धिः अस्ति अत्र। अस्ति। कयोः वर्णयोः मध्ये जष्ट्वसन्धिः भवति अत्र? विसर्गस्य अनन्तरं मृदुव्यञ्जनम् अथवा कयोः वर्णयोः मध्ये? Which two letters? तत् अधिकम्। अरे नहीं, न अन्य कोऽपि मा वदतु कृपया प्लीज। तद् अवज्ञानं हेलो जस्वसन्धि तद् अवज्ञानात् इति जस्त्व न भवेत्, तत् अधिकम् अवज्ञानात्। बराबर છે। આપણે ગોપીમાંથી વચ્ચે શું તમે નાનું નાનું લાવે ગેબર હતું શું કે? હા, હું પરમ દિવસે ईप्सितम् आप्तुम् इच्छति सन्नन्त प्रत्यय। उत्तमम्। कोऽपि सन्धि नास्ति महोदय इति मन्ये। समासः एव अस्ति। अत्र न दृश्यते वा? श्रेयः अधिकं पूज्य। That is उपद्मानीय सन्धि। कस्य उपद्मानीयः? कस्य उपद्मानीयः? पूज्य। विसर्गस्य उपद्मानीयः। विसर्गस्य उपद्मानीयः। Don't say that उपद्मानीय. So someone who doesn't know उपद्मानीय will say उपद्मानीय, from where that word comes from, right? प्रतिबध्नाति हि श्रेयः पूज्य. So श्रेयः and पूज्य उपद्मानीयः. So this sandhi is vikalpena bhavati. अतः तत्र न लिखितमस्ति। इप्सितं तदवज्ञानात् विद्धि, अत्रापि सन्धि जष्ट्व भवति।
अज्ञानात् अधिकं विद्धि जस्तु सन्धि अधिकानात् अज्ञानात् अधिकं विद्धि तकार अनन्तरं वकार भवति अकारं भवति अकार नास्ति वकार अस्ति मृदुव्यञ्जनम् अस्तु महोदय अस्तु पश्यतु तदवज्ञानात् अधिकं विद्धि जष्ट्वं श्रेयः अधिकं पूज्य विसर्गस्य उपद्मानीयः अत्र पश्यतु सामान्यार्थः कामधेनोः अनादरात् भवते सन्तानस्य अवरोधः उत्पन्नः तदेव उच्यते पूज्यानां पूजा न क्रियते चेत् शुभं न भवति प्रतिबध्नाति हि श्रेयः पूज्य पूज्यावतिक्रमः दिलीपः स्वस्य सन्तानाभावस्य कारणं वसिष्ठमुनिम् अपृच्छत् दिलीपः एकदा सुरभेः अपेक्षां कृतवान् स न जानाति स्म तथोपि दोषः जातः यः पूजयितुं योग्यस्य पूजां न करोति यस्य श्रेयसः प्राप्तो विघ्नः भवति अतः एव दिलीपेन अभीष्टं न प्राप्तम् इति वसिष्ठः वदति Mahodaya, in this poem, Kavi says indirectly tells the message, right? Yeah. Because this is a yatha uktam Arthantaranyasa. Arthantaranyasa. So a general topic or general sentence, ukto okti or a sukti, which has been explained by some other word, like example. Here he is giving an example because you didn't honor the Nandini, Nandini Surbhe was standing and you didn't did the puja and archana or pradakshina of that particular Surbhi Gau. So she considered that according to her, avajanasi mama tirashkaram abhavat iti sa manasi chintayati. Anena sa Dilipam Shaptavati asid. So what those persons who are deserved to be honored must be honored. Otherwise, our kalyana will be hindered. Astu. English meaning, as we see, do know that the attainment of your desire is bad, that disrespect towards the cow or omission of honor to those worthy of honor obstructs one's welfare. Shreyaha, welfare or kalyana. Anvayartham pashyamaha. Tadavajnanat tasyaha kamadhenoho anadarena atva tiraskarat atmanaha swasya dilipasya ipsitam aptum ishtam. Who desire of doing something, desire of getting some good for him, abhishtam. So you know the ipsitam, the sannanta pratyaya bhavati atra. Sargalam, vigna sahitam. Vignena saha bhavati sargalam. Argalam is a vignam. Sargalam vignena saha argalena saha vartate iti sargalam avarodha yuktam. Vidhi janihi vid dhatoho मध्यम पुरुष लोट लकार एक वचन ही यतः पूज्य पूजा व्यतिक्रमः पूजयितुम अर्चितुम योग्यस्य अपूजनम श्रेयः धर्मं सुकृतं कल्याणं मंगलम एतानि पदानि सन्ति प्रतिबध्नाति रुणद्धि अवरुणद्धि बोथ नाउ वाक्य विश्लेषणं विभक्तिश्च पश्यामः क्रियापदम द्वयम अस्ति अत्र विद्धि प्रतिबध्नाति. So if there are two kriyapadam, so we do anvaya separately. So we take one kriyapadam at a time and do the akanksha separately. Or it's called dandanvayaha, andanvayaha. So here we are doing a dandanvayaha.
So we are taking the first Kriya Padam as Vidhi. You know. Vidhi, lot lakar, you know. Janihi. Kaha vidhihi? Tvam vidhihi. Tvam iti asmabihi adhyariyate. Tvam dilipaha. Kim vidhi? Sargalam bhavati iti. Sargalam avarodhayuktam bhavati iti. Kim sargalam bhavati? Ipsitam. Kasya ipsitam? Atmanah. किमर्थम सार्गलं भवति? तदवज्ञानात्. यथा त्वया अवज्ञा क्रियते अनेन तव इप्सितं सार्गलं भवति. सो प्रथमस्य दण्डस्य अन्वयः कथं भवति? तदवज्ञानात् आत्मनः ईप्सितं सार्गलं भवति इति विद्धि. You know, विद्धि. Now second part, प्रतिबध्नाति. निश्चयेन हि इत्युक्ते निश्चयेन प्रतिबध्नाति हि. कः प्रतिबध्नाति? पूज्य पूजा व्यतिक्रमः. So this, if you don't offer a puja or do the honor of the desiring person, your welfare is hindered. किं प्रतिबध्नाति? श्रेयः. प्रेयः. अत्र कर्मपदम् आगच्छति. पूज्य पूजा व्यतिक्रमः श्रेयः प्रतिबध्नाति हि. निश्चयेन हि पूज्य पूजा व्यतिक्रमः श्रेयः प्रतिबध्नाति. सो सेकंड दण्डान्वयः. संपूर्ण अन्वयं कथं भवति? तदवज्ञानात् आत्मनः ईप्सितं सार्गलं भवति इति विद्धि. पूज्य पूजा व्यतिक्रमः श्रेयः प्रतिबध्नाति. अवगन्तुं शक्नोति वा? शङ्का नास्ति अस्मिन्? If you have any doubt, please ask. Sorry. Vyatikrama, if you are not doing what is you are supposed to do. Okay. धन्यवाद. व्याकरणंशाः समासश्च. ईप्सितं. प्रश्नः अस्ति वा दक्षा भगिनी? भवानी भगिनी? आं महोदय, सार्गलम् इत्युक्ते किम् अर्थम्? रोधनम्, अवरोधनस्य कारणम्. It's like a lock or something, door, something which is hindering your what you are desiring. Oh, okay. Thank you. It creates a badha. अस्तु. ईप्सितम्. अकारान्त नपुंसकलिंग द्वितीया विभक्ति एकवचनम्. आप धातोः सन् प्रत्ययः. इदानीं पुनः कृत प्रत्ययः. यदा आप धातोः सन् प्रत्ययः भवति तर्हि इप्सा इति वयं जानीमः. अस्माभिः कोविदस्तरे पठितम्. अनेन सह कृतः प्रत्ययस्य योजनेन इप्सितम् इप्सित इति प्रातिपदिकस्य निर्माणं भवति. अनेन नपुंसकलिंग द्वितीया विभक्तौ इप्सितम् ईप्सितं भवति. आप्तुम् इच्छा इप्सा. आप्तुम् इच्छुः इप्सुः. तदवज्ञानात्. तस्याः अवज्ञानं. तदवज्ञानं तस्मात्. तस्याः अवज्ञानात्. So tadavajnanam tasmat. So in the samasa also you must have does that tava shabda and mat shabda has been taken as tat and mat. So tat and avajnanam has been combined, joined to form tadavajnanam, and then panchami tadavajnanat. षष्ठी तत्पुरुषमासः तस्याः अवज्ञानं तस्मात्. अकारान्त नपुंसकलिंग पंचमी विभक्ति एकवचन. So please know that tasyaha avajnanam is a षष्ठी तत्पुरुष समास padam, but here it is used in a panchami vibhakti. Don't confuse between these two. Why here you are liking the षष्ठी and you are saying is panchami? Because this padam is
constructed as a Shashti Vibhakti, Shashti Tatpurusha Tatyaha Avajnanam. But here the whole word has been used in the Panchami Vibhakti. Ava iti upasargena saha nya iti dhatoho lyut pratyaya bhavati. Avajnanam. Avajnanam. And mind you, lyut pratyanta shabdaha sarve shashti vibhaktiyanta bhavanti. Astu, when you are using a lyut pratyanta shabdaha, always you have to use in a shashti vibhakti. Yada पाठ मया पठितम अथवा हम बालकः पठति, बालकः पाठ पठनं करोति, पठनं करोति, बालकः पाठस्य पठनं करोति, श्लोकस्य पठनं करोति. अस्तु, पठनं we have converted into from the kriyapadam to the krudanta. Now we have to use always is the Shashti Vibhakti. Okay. Vidhi. With Gnane iti dhatoho kartari lot lakare madhyam purusha parasnaipadi ekvachan rupam. Vid iti dhatoho, with Gnane iti dhatoho kartari loti ityukte lot lakare madhyam purusha parasnaipadi ekvachan rupam. Vidhi. Sargalam. Viha uktam argalena saha vartamanam vartate iti. Saha purvapada bahuvrihi samasa. Akaranta napunsanklinga dvitiya ekvachanam. Sargalam iti pulingam bhavati mahodaya. Sargalaya iti na bhavati. Sargalaya sahitam. I get confused. What you are asking? Argalena saha iti. But here this word is a tritiya vibhakti and sabda argalena saha vartamana. So it is called saha purvapada samasa, bahuri samasa. Saha purvapadana. Okay, so bharya ya saha vartate. Sabharya. Right? Bharya ya saha vartate. It's a tritiya vibhakti of bharya. Right? Bharya ya saha vartate. But sabharya kaha. Here it is not a tritiya tatpurusha samasa. Sabharya. Argalaya. It is not Argalaya. Astu mahodaya. Argalena. It is a napunsanklinga shabda. Ramavat athva phalavat shabda chalati. Ramavat ityukte pada parantu tritiya vibhakto samanam bhavati. Phalam. Argala ityukte kim mahodaya? Argalam is like something hindrance that comes with that. When we are basically the actual meaning is the lock or something we put behind the door to keep it from opening. In the previous time, there was a wooden stopper as we say, which you are kept behind the wood so it is not opened from the front. If someone is pushing from outside, it doesn't get open. We just, after the lock, we put a wooden log inside, so it prevents from locking. So here it is saying, because of that tiraskaraha, your hindrance, you are ipsitam tvam na praptum shaknosi iti saha vadati. There is a hindrance, badha bhavati. Saha apamanam badhate iti saha vadati. Mahodaya, argalam ityukte hindrance, okay. Argala ityukte kim mahodaya? Argala stotram iti asti. I thought it will come in. I thought it will come somewhere. Argala stotram asti. I know, Argala stotram asti eva. But maybe it is to remove all the badhas. It may be because of the same purpose. Dhanyawad. It looks like Gujarati word agadiyo. Exactly. मैंने शब्द याद न तो आओ तो हमें धोको कहता था ने. Okay. अस्तु. सार्गलं जातम्. आत्मनः नकारान्तः पुल्लिंग षष्ठी विभक्ति एकवचनम्. कः शब्द प्रातिपदिकं किम्? आत्मनः. आत्मन् शब्दम्. आत्मन् शब्दम्. नकारान् नपुंसकलिङ्गम्. न अत्र पुल्लिङ्गम्.
आत्मन् नकारान्तः पुल्लिङ्ग् षष्ठी एकवचनं प्रतिबध्नाति प्रति इति उपसर्गेण सह बन्ध इति बन्धने धातुः कर्तरि लटि लट् लकारे प्रथम पुरुष एकवचन परस्मैपदी रूपम् प्रतिबध्नाति हि अव्ययम् श्रेयः श्रेयस् इति सकारान्त शब्द नपुंसकलिंग द्वितीया एकवचनम् पूज्य पूजा व्यतिक्रमः पूजयितुं योग्यः पूज्याः पूज इति धातोः यत् प्रत्ययः अर्हतुं योग्याः सो पूजा अर्हितुं शीलं येषां ते इट इज कॉल्ड पूज्याः राइट एंड यत् प्रत्ययः पूज्य पूजा पूज्यानां पूजा षष्ठी तत्पुरुष पूज्य पूजा व्यतिक्रमः पूज्य पूज्यायाः व्यतिक्रमः षष्ठी तत्पुरुष समास व्यतिक्रमः अत्यस्य उत्पत्ति किं भवति वि इति उपसर्ग अधिकम अति इति उपसर्ग क्रम इति धातोः घञ् प्रत्ययः we don't go into these details but I like to put these details so if you require you can just note it down otherwise just leave it like that व्यतिक्रमः अस्य पदस्य उत्पत्ति कथं भवति वि उपसर्ग अति इति उपसर्ग क्रम इति धातोः घञ् प्रत्ययः अकारान्त पुल्लिंग प्रथमा एकवचनम् अस्तु एतस्मिन् सन्देहः नास्ति वा क्रम इति पदस्य मीनिंग कः महोदय कस्य पदस्य क्रम धातु क्रम धातु तर्हि मया प्रयत्नं क्रमणे इत्युक्ते मूमेण्ट् एव भवति मूमेण्ट् क्रम आदिवृक्षपयोः to ascend there are so many different words so many different meanings of a dhatu I just read it out so pada vikshepe it can be to walk to step to go ahead to cross to leap to ascend to protect to approach there are these meanings now sama महोदय गै प्रत्ययः कुत्र कुत्र कथम् आगच्छति इति कथं जानीमः no for that you have to study the pratyayas I cannot do it now so basically ghai pratyaya is used to create a bhava and second time to create a kriya a karta of that particular kriya child I have my famous example ramu ramate iti ramu क्रीडायाम इति धातोः अस्ति खलु रमु क्रीडायां धातोः यदा वयं घञ् प्रत्ययस्य योजनं कुर्मः चेत् राम इति प्रातिपदिकं भवति सो रमु इति क्रीडा कः करोति राम करोति सो राम इति इत्यस्य धातोः क्रियारूपेण आगच्छति राम इति रमु अधिकं घञ् तो राम इति प्रातिपदिकम् Now, if you are using a lut pratyaya, so ramanam. लुडन्तः अवगन्तुं शक्यते महोदय गै किञ्चित् another example महोदय I just gave another example ghaya is not a standard pratyaya so it is not taught everywhere but in the future when we'll take the class we'll definitely take this अस्तु एतस्मिन् कोऽपि सन्देहः अस्ति वा पूजयितुं योग्यः पूजार्हः भवति वा there's a different पूजयितुम् अर्हाः you have using a different पूजाम् अर्हतिम् अर्हितुं येषां से so how do we differentiate how do we do the vigrahah that depends on that पूजयितुं योग्याः so पूज्याः so when we are saying पूजयितुं पूजाम् अर्हतुं
अर्हतुम शीलम येषाम ते पूजार्हा. We are using a arha shabda and tasya tumannanta shabda arhitum yogyaha. So it will be pujarha. Here we are using a puj plus yat pratyaya. So it will be pujya. अन्य प्रत्ययं भवति. The difference of per pratyaya. पूज्य. पूज्य धन्यवादः. पूजा व्यतिक्रमः. अस्तु. नेक्स्ट श्लोकः 80तमः श्लोकं पश्यामः. इदानीं कामधेनुः सेवितुं न शक्या इति वसिष्ठः वदति. कस्मिंश्चित् कदाचित् दिलीपस्य मनसि आगच्छति, इदानीं मया दोषः कृतः, इदानीं तत्र तया सह तस्याः समीपं गत्वा क्षमायाचनां करोमि. परन्तु वसिष्ठः आदौ एव वदति, सः सुरभिः इदानीं न प्राप्यते. अस्मिन् लोके नास्ति, स्वर्गलोके अपि नास्ति. सा पाताललोकं गतवती इदानीम् उपविष्टा आसीत्. अत्र प्रचेतसः इत्युक्ते वरुणस्य दीर्घकालयुक्तं हविषं यागं करोति. वरुणः दीर्घकालयुक्तम् एकं यागं करोति. तदर्थं यत्किदि सामग्र्यः आवश्यकी अस्ति, दुग्धं यत्किमपि अस्ति, तेन कारणेन सा सुरभिः पाताललोकम् अधितिष्ठति. तत्रैव अस्ति इदानीं. तत्र गन्तुं न शक्यते. इदानीं केन कारणेन न शक्यते? भुजङ्गपिहितद्वारं सर्पेण इति पिहितं कृतम् अस्ति द्वारं. सर्पेण रक्षितम् अस्ति यत्र, तत्र पाताललोकं प्रति न गन्तुं शक्यते इति सः वदति. सुरभेः समीपं न गन्तुं शक्यते. केन कारणेन? सा पाताललोकम् अधितिष्ठति. अनेन त्वया तस्याः समीपं गन्तुं न शक्यः इति वदति. हविषे दीर्घसत्रस्य सा चिदानीं प्रचेतसः भुजङ्गपिहितद्वारं पातालम् अधितिष्ठति. हविषे दीर्घसत्रस्य सा चिदानीं प्रचेतसः भुजङ्गपिहितद्वारं पातालम् अधितिष्ठति. एकवारं कोऽपि वदतु. अहं वदामि. हविषे दीर्घसत्रस्य सा चेदानीं प्रचेतसः भुजङ्गपिहितद्वारं अधितिष्ठति. पातालं न पातालम्. पातालमधितिष्ठति. उत्तमं. सामान्यरूपे वयं ज्ञातुं शक्नुमः. ये दाक्षिणात्याः सन्ति ते अळकारस्य उच्चारणं कुर्वन्ति एव, परन्तु अत्र संस्कृतभाषायाम् अळकारस्य बहुषु स्थानेषु उच्चारणं न भवति. केषुचित् स्थानेषु एव वयं द्रष्टुं शक्नुमः यत् अग्निमीळे इति कदाचित् वेदे भवति, परन्तु सामान्यरूपे अळकारस्य उच्चारणं न भवति. अत्र अनेन लकारस्य उच्चारणं करणीयम्. अस्तु, धन्यवादः. हविषे दीर्घसत्रस्य सा चेदानीं प्रचेतसः भुजङ्गपिहितद्वारं पातालमधितिष्ठति. उत्तमम्. सत्यासी भगिनी. महोदय. हविषे दीर्घसत्रस्य सा चेदानीं प्रचेतसः भुजङ्गपिहितद्वारं पातालमधितिष्ठति. प्रथमं शब्दः एकवारं पुनः उच्चारणं करोतु. हविषे दीर्घसत्रस्य हविषे मूर्धन्यषकार. हविषे दीर्घसत्रस्य सा चेदानीं प्रचेतसः भुजङ्गपिहितद्वारं पातालमधितिष्ठति. उत्तमम्. धन्यवादः. मैथिली भगिनी, वक्तुं शक्यते वा?
आं महोदय शक्नोमि। वदतु। हविषे दीर्घसत्रस्य सा चेदानीं प्रचेतसः भुज भुजङ्गविहिताद्वारं भुजङ्गविहिताद्वारं पातालम् अधितिष्ठति पातालम् अधितिष्ठति. That I'm trying to pronounce the Mahaprana. Sometimes it comes, sometimes it Okay, doesn't. doesn't matter. You more important is that you are trying. Trying is more important. హలో నమస్కారం ఒక నిమిషంలో చేస్తా कृपया म्यूट भवन्तु. లేదు इदानीं महोदय कौशिक महोदय भवान् वक्तुम् इच्छति वा? हविषे दीर्घसत्रस्य सा चेदानीं प्रचेतसः भुजङ्गपिहितद्वारं पातालम् अधितिष्ठति. उत्तमम्. इदानीं अहं वदामि. नमस्कारः महोदय. नमस्कारः, वदतु. हविषे दीर्घसत्रस्य सा चेदानीं प्रचेतसः भुजङ्गपिहितद्वारं पातालमधितिष्ठति. उत्तमम् उत्तमम्. इदानीं पदविवरणं करोति पदच्छेदः. मनोरमा भगिनी, भवती तूष्णीमेव तिष्ठन्ती अस्ति इदानीं, वदतु. श्लोकमध्ये सन्धिविग्रह करणीयं? करणीयं करोमि. इदानीं शनैः गच्छामः. हविषे दीर्घसत्रस्य सा च इदानीं प्रचेतसः भुजङ्गपिहितद्वारं पातालम् अधितिष्ठति. उत्तमम्. सन्धिविषये ज्ञापयतु कृपया. च इदानीं गुणसन्धिः तदेव. सामान्यतया वयम् एतेषु सर्वेषु श्लोकेषु अनुस्वार सन्धयः भवन्ति, परन्तु वयं it's very common sandhi, so I am not taking it as a sandhi, right? Any specific sandhi यदा भवति चेत् वयं तस्य कुर्मः, परन्तु यदा अनुस्वार सन्धि यदा परीक्षायाम् अथवा किमपि अयं श्लोकः आगच्छति चेत् निश्चयेन इति लेखनीयम्. अस्तु, सन्धिविषये अस्माभिः दृष्टम्. एकमेव सन्धि अस्ति अत्र, च अधिकम् इदानीं गुणसन्धिः. इदानीं पश्यतु, सामान्यार्थः यथा उक्तं, सा कामधेनुः इदानीं सर्पैः सुरक्षितद्वारे पाताले वर्तते. तत्र वरुणः दीर्घकालं यावत् प्रवर्तमानं यागं कुर्वन्नस्ति. यागाय उपेक्षितं दध्यादिकं प्रदातुं सा कामधेनुः सम्प्रति पाताललोके निवसति. सो भुजङ्गपिहितद्वारं सर्पद्वारा पिहितं वा सर्पेण रक्षितम्. We say that in the Patala Loka, it's a Nimasasthana of Sarpa. So it is mentioned here that Sarpeda Pihita Dwaram. Pihita means locked, no? Locked. कामधेनोः सुरभेः पूजा करणीया चेत् अधुना सा कुत्र लभ्यते इति राजा दिलीपः ज्ञातुम् इष्टवान्. मुनिः वसिष्ठः कथयति यत् सा च कामधेनुः इदानीं वरुणस्य चिरकालसाध्ययागार्थं दध्यादि हविः सम्प्रदानाय पातालं गता अस्ति. पाताललोकस्य द्वारं सर्पैः अवरुद्धम् अस्ति. अतः भवान् तां सेवितुं तत्र गन्तुं नार्हति, न शक्नोति. अस्तु, अस्मिन् सन्देहः नास्ति वा? अवरुद्धम् इत्युक्ते बन्द, लॉक्ड or closed. Closed, अवरुद्धम्. That heavenly cow, however, is at present dwelling in the Pataloka, the gates of which are blocked up or guarded by serpents,
for the supply of oblations in the prolonged sacrificial session which Varuna has instituted. अन्वयार्थं पश्यामः. सा इत्युक्ते कामधेनुः सुरभेः, कामधेनुः सुरभि च इत्युक्ते तथा इदानीम् अधुना दीर्घसत्रस्य यस्य देवस्य यागविशेषः चिरकालसाध्यः भवति तादृशस्य चिरकालं प्रवर्तमानं यागं कुर्वतः. So that particular yagna which constituted for a very long time. In the previous time there was Ashwamegh yagna and all these type of yagnas which used to take so many months to complete, because yavat paryantam ashvaha puram na pratigacchati tavat paryantam yagnasya samaptihi na bhavati. अस्तु. भुजङ्गपिहितद्वारं सर्पैः अवरुद्धद्वारं ततः दुष्प्रवेशं प्रवेष्टुं दुष्करः भवति. तस्मिन् पातालं रसातलम् अधितिष्ठति अध्यास्ते वर्तते. क्रियापदम् अधितिष्ठति विभक्ति प्रथमा विभक्तौ सा, द्वितीया विभक्तौ भुजङ्गपिहितद्वारं. पातालं चतुर्थी हविषे, षष्ठी प्रचेतसः दीर्घसत्रस्य अव्ययं च इदानीम्. अत्र एक एक्स्ट्रा है सर इसमें भुजंग पिहित. इदानीम् अधितिष्ठति इति आकांक्षाक्रमं वयं स्वीकुर्मः. क्रियापदं तत् क्रियापदं वयं प्रश्नान् पृच्छामः. अधितिष्ठति, का अधितिष्ठति? सा अधितिष्ठति. सा इत्युक्ते सुरभिः कामधेनुः. कम् अधितिष्ठति? पातालम् अधितिष्ठति. कीदृशं पातालं? भुजङ्गपिहितद्वारं. किमर्थम् अधितिष्ठति? हविषे. कस्य हविषे? प्रचेतसः. कीदृशस्य प्रचेतसः? दीर्घसत्रस्य. कदा अधितिष्ठति? इदानीं. Now that he is in the Patala Loka to provide the supply or the supplying the necessary things like milk and similar for that Dirghkala Yagna which has been conducted by Varuna. So अन्वयं कथं भवति? सा च इदानीं दीर्घसत्रस्य प्रचेतसः हविषे भुजङ्गपिहितद्वारं पातालम् अधितिष्ठति. Now, can anyone tell me what is the peculiarity of Patalam Adhitishtati? Patalam Adhitishtati. Normally, total phase you use seven. Ekam is used. When Adhi upasargena saha stha or shtha dhatu tara bhavati तथा as dhatu bhavati अथवा shing dhatu bhavati तत्र कर्मपदं भवति. या साधारणरीत्या अधिकरण भवति सप्तमी भक्ति. But when you are using a word adhi iti upsarga, not upasarga but avyayam, so it has to be in dvitiya vibhakti. Adhyaste iti. So you always keep in mind. So if I don't use the word or the upsarga adhi, I can say saptami. So he is patale tishtati. No. Patale tishtati. Parantu patalam adhitishtati. Patale tishtati. Patalam adhitishtati. भवान् प्रचेतसः इत्यस्य आगच्छामि. वरुणस्य हविषे. हविष् इति सकारान्त हविस् इति शब्दः नपुंसकलिङ्ग
चतुर्थी एकवचनम्। दीर्घसत्रस्य दीर्घं सत्रं यस्य सः तस्य, something which has a long duration. अत्र यागः दीर्घं सत्रं यस्य सः तस्य, अकारान्त पुल्लिंग षष्ठी एकवचनम्। सा तकारान्त तद सर्वनाम शब्दः स्त्रीलिंग शब्द प्रथमा एकवचनम्। च तथा इदानीम् अव्ययम्। प्रचेतसः सकारान्त प्रचेतस् इति शब्दः पुल्लिंग षष्ठी एकवचनम्। भुजंग पिहित द्वारम। Now what is भुजंग? So भुजम वक्रम गच्छति इति, ऐसे टेढ़े मेढ़े जाते हैं, भुजम वक्रम गच्छति इति भुजंगः। Now भुजंग पिहितम, भुजंगेन पिहितम तृतीया तत्पुरुष समासः। भुजंग पिहित द्वारम, भुजंग पिहितम द्वारम यस्मिन् तत् पातालम। Now what we are gradually doing of coming to a final visheshana which can be used with patalam. So which type of patalam? Bhujanga pihita dwaram patalam. Bhujanga pihita dwaram yasya tat or yasmin tat. Okay. Bhujanga pihita dwaram yasmin tat bahuvrihi samasa akaranta napunsakalinga shabda dvitiya ekvachanam. Now you are getting a little bit of that samasa. How do we define samasa? When there is a tatpurusha samasa, when there is a karmadhare samasa, and when there is a bahuvrihi samasa. Okay? Mahodaya, bhujangaha upapada khalo? Ha, upapada samasa. Yes. Bhujam ityukte vakram. भुजम गच्छति इति भुजंगः। भुजम वक्रम न, भुज इत्युक्ते वक्रम। I should have put it in the comma. अत्र सर्पम् इति भवति खलु महोदय? भुजङ्गैः विहितं सर्पैः. We don't, when we are doing a samasa, we keep a pratipadikam. We don't say bhujangaihi. We say bhujangaihi api bhavitum shakyate, ekamev sarpah api bhavitum shakyate. If you say, if you have seen the movie अर्थमेव समानम्, अर्थं तु समानमेव स्यात्, परन्तु कदाचित् मनसि आगच्छति एकमेव सर्पः कथं भवेत्, बहवः सर्पाः स्युः। अस्तु, भुजङ्गं, भुजम् इत्युक्ते वक्रं गच्छति इति भुजङ्गः। सामान्यतया अस्य So here bhujam doesn't mean arms. No, this is bhuja. Arms is bhuja, not bhujam. Bhujam is vakram. Okay. So vakram gacchati. Similarly, like uragaha, urang gacchati. Ura is chest. The one who is going by the chest. So urasa gacchati. Urasa gacchati. Urasa gacchati iti uragaha. Similar, same meaning is the same. But my understanding is this is upapada. Urasa gacchati iti. Ha, urasa gacchati. That is a different. I am just explaining the different word. Urasa gacchati iti uragaha. The same meaning. Bhujam urasa. Here what is trying is just saying that movement. Someone who is going by the chest, by means of chest. But here it is specifying that vakram gacchati. So he doesn't. They doesn't go straight line. By zigzag manner. So that is why bhujam pihita dwaram. Patalam akaranta napunsankalinga dvitiya ekvachanam adhitishtati adhi iti upasargena saha stha shtha iti mula dhatuhu gati nivruttau iti arthaha dhatuhu kartari lati इत्युक्ते लट् लकारे प्रथम पुरुषः एकवचन परस्मैपदी रूपम् अधितिष्ठति। यथा अत्र यथा उक्तम् अत्र अधि उपसर्गेण सह यदा शिङ् धातु स्था धातु तथा आस् धातुः आगच्छति तेन एतेषां यः आधारः भूतशब्दः अस्ति तत् कारकं कर्मसंज्ञकं भवति। यथा वैकुण्ठः अत्र
हरिः वैकुंठम अधिशेते. वैकुंठा इति आधार अस्ति. Had it been सप्तमी without adhi, Vishnu Vaikunthe Shete iti artha. So he was sleeping in Vaikuntha. Harihi Vaikuntam Adhitishtati Stha dhatu. Vishnu Vaikunthe Tishtati iti artha. Harihi Vaikuntam Adhyaste. Vishnu Vaikunthe Aste. Aste iti Upavishati. As dhatu. So this is Adhishingastastyam karmaha. This is the sutra. Adhishingasthasam karmaha. Karma, sorry. 1446. अस्तु तर्हि वयम् अद्य समापयामः. बहुकालः व्यतीतः.